ॐ श्री गणेशाय नमः। अथ श्री व्यासतीर्थ विरचितं श्री हनुमत स्तोत्रम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्ता कुण्डलादिविभूषितां सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ तुङ्गमाधितरङ्गस्य वातेन परिशोभिते नानादेशागतैः षद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्ते सम्प्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभते भीष्टं षड्मासाभ्यन्तरे खलु। पुत्रार्थे लभते पुत्रं यशोऽर्थे लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोति यत्र सन्देहं स याते निरयं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्ता कुण्डलादिविभूषितां सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ तुङ्गमाधितरङ्गस्य वातेन परिशोभिते नानादेशागतैः षद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्ते सम्प्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभते भीष्टं षड्मासाभ्यन्तरे खलु। पुत्रार्थे लभते पुत्रं यशोऽर्थे लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोति यत्र सन्देहं स याते निरयं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्ता कुण्डलादिविभूषितां सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ तुङ्गमाधितरङ्गस्य वातेन परिशोभिते नानादेशागतैः षद्भिः
सेव्यमानं नृपोत्तमहे धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्ते सम्प्रभां व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभते भीष्टं षड्मासाभ्यन्तरे खलु पुत्रार्थे लभते पुत्रं यशोऽर्थे लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याते निरयं ध्रुवम् नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्ता कुण्डलादिविभूषितां सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौषधा तुङ्गमाधितरङ्गस्य वातेन परिशोभिते नानादेशागतैः षद्भिः सेव्यमानं नृपोत्तमहे धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्ते सम्प्रभां व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभते भीष्टं षड्मासाभ्यन्तरे खलु पुत्रार्थे लभते पुत्रं यशोऽर्थे लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याते निरयं ध्रुवम् नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्ता कुण्डलादिविभूषितां सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौषधा तुङ्गमाधितरङ्गस्य वातेन परिशोभिते नानादेशागतैः षद्भिः सेव्यमानं नृपोत्तमहे धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्ते सम्प्रभां व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभते भीष्टं षड्मासाभ्यन्तरे खलु पुत्रार्थे लभते पुत्रं यशोऽर्थे लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः
यः करोत्यत्र सन्देहं स याते निरयं ध्रुवम् नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणम् नानारत्नसमायुक्ता कुण्डलादिविभूषिताम् सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौषधा तुङ्गमाधितरङ्गस्य वातेन परिशोभिते नानादेशागतैः षद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्ते सम्प्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभते भीष्टं षड्मासाभ्यन्तरे खलु पुत्रार्थे लभते पुत्रं यशोऽर्थे लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याते निरयं ध्रुवम् नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणम् नानारत्नसमायुक्ता कुण्डलादिविभूषिताम् सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौषधा तुङ्गमाधितरङ्गस्य वातेन परिशोभिते नानादेशागतैः षद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्ते सम्प्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभते भीष्टं षड्मासाभ्यन्तरे खलु पुत्रार्थे लभते पुत्रं यशोऽर्थे लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याते निरयं ध्रुवम् नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणम् नानारत्नसमायुक्ता कुण्डलादिविभूषिताम् सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौषधा तुङ्गमाधितरङ्गस्य वातेन परिशोभिते नानादेशागतैः षद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः
भजामि श्रीहनुमन्तं हेमकान्ते सम्प्रभां व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभते भीष्टं षड्मासाभ्यन्तरे खलु पुत्रार्थे लभते पुत्रं यशोऽर्थे लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्।